श्रीगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। गोदास्तुतिः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्रीविष्णुचित्तकुलनन्दनकल्पवल्लीं श्रीरङ्गराजहरिचन्दनयोगदृश्यां साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्यशरणं प्रपद्ये। वैदेशिकश्रुतिगिरामपि भूयसीनां वर्णेषु मातिमहिमा न हि मादृशां ते इत्थं विदन्तमपि मां सहसैव गोदे। मौनदृहो मुकरयन्ति गुणास्त्वदीयाः त्वत्प्रेयसश्रवणयोरमृतायमाणां तुल्यां त्वदीयमणिनूपुरसिञ्जितानां गोदे त्वमेव जननी त्वदभीष्टवार्हां वाचं प्रसन्नमधुरां मम संविदेहि। कृष्णान्वयेन तदतीं यमुनानुभावं तीर्थैर्यथावदवगाह्य सरस्वतीं ते गोदे विगस्वरधियां भवती कटाक्षात् वाचस्फुरन्ति मकरन्दमुजः कवीनाम्। अस्मादृशामपकृतौ चिरदीक्षितानाम् अन्नाय देवि दयते यदसौ मुकुन्दः तन्निश्चितं नियमितस्तव मौलिधाम्ना तन्त्रीनिनादमधुरैश्च गिरां निगुम्बैः। शोणाधरेऽपि कुचयोरपि तुङ्गभद्रां वाचां प्रवाहनिवहेऽपि सरस्वती त्वम् अप्राकृतैरपि रसैर्विरजा स्वभावात् गोधापि देवि गमिदुर्ननु नर्मदासी। वल्मीकतश्रवणतो वसुधात्मनस्ते जातो बभूव स मुनिस्कविसार्वभौमः गोदे किमद्भुतमिदं यतमी स्वदन्ते वक्त्रारविन्दमकरन्दनिभाः प्रबन्धाः भोक्तुं तव प्रियतमं भवतीव गोधे भक्तिं निजां प्रणयभावनया कृणन्तः उच्चावचैर्विरहसङ्गमजैरुदन्तैः शृङ्गारयन्ति हृदयं गुरवस्त्वदीयाः। मादः समुत्थितवतीमधिविष्णुचित्तं विश्वोपजीव्यममृतं वचसा दुहानां तावच्चितं हिमरुचेरिव मूर्तिमन्यां सन्तः पयोदितुहितो सहजां विदुस्त्वां तातस्तु ते मधुभिदस्तुतिलेशवस्यात् कर्णामृतैस्तुतिशतैरनवाप्तपूर्वं त्वन्मौलिगन्धसुभगामुपहृत्य मालां लेभे मगतरपदानुगुणं प्रसादम्। दिग्दक्षिणापि परिभक्त्रिमपुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात् यत्रैव रङ्गपदिना बहुमानपूर्वं निद्रालुनापि नियतं निहताः कटाक्षाः। प्रायेण देवि भवदीव्यपदेशयोगात् गोदावरी जगदितं पयसा पुनीते यस्यां समेत्य समयेषु चिरं निवासात् भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः। नागेशयस्सुतनुपक्षिरतः कथं ते जातः स्वयंवरपतिः पुरुषः पुराणः एवं विदा समुचितं प्रणयं भवत्याः सन्दर्शयन्ति परिहासगिरः सखीनां
त्वद्भुक्तमाल्यसुरभीकृतचारुमौलेः हित्वा भुजान्तरगतामपि वैजयन्तीम् पद्युस्तवेश्वरिमितः प्रतिकातलोलाः पर्हादपत्ररुचिमारचयन्ति भृङ्गाः आमोदवद्यपि सदा हृदयङ्गमापि रागान्वितापि ललितापि गुणोत्तराभि मौलिश्रजा तव मुकुन्दकिरीटबाजा गोदे भवद्यदरिता खलु वैजयन्ती त्वन्मौलिदामणि विभो शिरसा गृहीते स्वच्छन्दकल्पितसपीतिरसप्रमोदाः मञ्जुस्वनामतुलिहो विदधु स्वयं ते स्वायंवरं कमपि मङ्गलतूर्यघोषम् विश्वायमाणरजसा कमलेन नाभौ वक्षस्थले च कमलास्तनचन्दनेन आमोदितोऽपि निगमैर्विभुरङ्घ्रियुग्मे दत्तेन तेन शिरसा तव मौलिमालां चूडापदेन परिगृह्य तवोत्तरीयं मालामपि त्वदलकैरतिवास्य दत्तां प्रायेण रङ्गपदिरेश बिभर्ति गोधे सौभाग्यसम्पदभिषेकमहाधिकारम् तुङ्गैरकृत्रिमगिरस्वयमुत्तमाङ्गैः यं सर्वगन्ध इति सादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः सोऽपि त्वदीयकुटिलालकवासिताभिः धन्ये समस्तजगतापि दुरुत्तमाङ्गे त्वन्मौलिमाल्यभरसंवरणेन भूयः इन्दीवरस्रजमिवाददति त्वदीयानि आगे कराणि बहुमानविलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्यपरिवृत्तिमभिष्टुवन्तः वाचालयन्ति वसुधेरसिकास्त्रिलोकीं न्यूनातिगत्वसमता विषयैर्विवादैः दूर्वादलप्रतिमया तव देहकान्त्या कोरोचनादृचिरया च रुचेन्दिरायाः आसीदनुज्जितशिखावळकण्ठशोभम् माङ्गल्यतं प्रणमतां मधुवैरिगात्रम् अर्च्यं समर्च्य नियमैर्निगमप्रसूनैः नातं त्वया कमलया च समेयिवांसं मादश्चिरं निरविशन्निजमादिराज्यं मान्यामनुप्रभुतयोऽपि महीक्षितस्ते आर्द्रापराधिनि जनेभ्यभिरक्षणार्थं रङ्गैश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवती यदि तत्र नासीत् प्रायेण देवि वदनं परिवर्तितं स्यात् गोदे गुणैरपणयन् प्रणतापराधान् भ्रूक्षेपयेव तव भोगरसानुकूलः कर्माणुबन्धिफलदानरथस्य भर्तुः स्वातन्त्र्यदुर्व्यसनमर्मपिता निदानम् रङ्गे दडिद्गुणवतो रमयैव गोधे कृष्णाम्बुदस्य घटितां कृपया सुवृष्ट्या दौर्गद्यदुर्विषविनाशसुधानदीं त्वां सन्तः प्रबध्य समयन्त्य चिरेण तापान् जातापराधमपि मामनुकम्प्य गोधे गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः वात्सल्यनिर्भरतया जननी कुमारम् स्तन्येन वर्धयति दष्टभयोतरापि जातापराधमपि मामनुकम्प्य गोधे गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः
वात्सल्यनिर्भरतया जननी कुमारम् स्तन्येन वर्धयति दष्टभयोतरापि शतमगमणिनीला चारुकल्हारहस्ता स्तनभरणमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलगविनिहितापि षड्भिराकृष्टनाथा विलसतु हृतिगोदा विष्णुचित्तात्मजानः शतमगमणिनीला चारुकल्हारहस्ता स्तनभरणमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलगविनिहितापि षड्भिराकृष्टनाथा विलसतु हृतिगोदा विष्णुचित्तात्मजानः इति विकसितभक्तेरुत्थितां वेङ्कटेशात् बहुगुणरमणीयां भक्तिगोदास्तुतिं यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् इति विकसितभक्तेरुत्थितां वेङ्कटेशात् बहुगुणरमणीयां भक्तिगोदास्तुतिं यः स भवति बहुमान्यः श्रीमतो रङ्गभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः इति गोदास्तुतिः।